ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनन्येव शमोनय स्वाहा ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्ये नमो नमः शिवाय ॐ ॐ ॐ श्रीगुरुभ्यो नमः मोगिलचर्ल वेणुगोपाल दत्तात्रेय नमः ॐ द्रौं दत्तात्रेय नमः श्री बृहस्पति देव्यै नमः श्री गुरुदेवतायै नमः ओम श्री गुरुग्रहाय नमः श्री बृहस्पति पंचविंशति नाम स्तोत्रम चराचर गुरुं नौमि गुरुं सर्वोपकारकं यस्य संकीर्तनादेव क्षणादिष्टं प्रजायते बृहस्पतिस्सुराचार्यो नीतिज्ञो नीतिकारकः गुरुजीवोऽधवागीशो वेदवेत्ता विदाम्बरः सौम्यमूर्तिः सुधा दृष्टिः पीतवासा पितामहः अग्रवेदी दीर्घश्मश्रु हेमाङ्गः कुङ्कुमच्छविः सर्वज्ञः सर्वदः सर्वपूज्यो ग्रहेश्वरः अत्यधामाक्षमाली च ग्रहपीडानिवारकः पञ्चविंशतिनामानि गुरुं स्मृत्यातु यः पठेत् आयुरारोग्यसम्पन्नो धनधान्यसमन्वितः जीवेद्वर्षशतं साग्रं सर्वव्याधिविवर्जितं कर्मणा मनसा वाचा यत्पापं समुपार्जितं तदेतत्पठनादेव दह्यते अग्निरिवेन्दनम् हरिवेन्दनम् गुरोर्जनेरर्चयेद्यस्तु पीतवस्त्रानुलेपनैः धूपदीपोपहारैश्च विप्रभोजनपूर्वकं पीडाशान्तिर्भवेत् तस्य स्वयमाह बृहस्पतिः मेरुमूर्ध्नि समाक्रान्तो देवराजपुरोहितः ज्ञाता यः सर्वशास्त्राणां स गुरुः प्रीयतां मम इति बृहस्पति स्तोत्रं सम्पूर्णम् बृहस्पति श्री बृहस्पति पंचविंशति नाम स्तोत्रं రెండవ భాగం बृहस्पतिस्सुराचार्यो दयावान् शुभलक्षणः लोकत्रय गुरु श्रीमान् सर्वज्ञः सर्वकोविदः सर्वेशः सर्वधावेष्टा सर्वजः सर्वपूजितः अक्रोधनो मुनिश्रेष्ठो नीतिकर्ता गुरुः पिता विश्वात्मा विश्वकर्ता च विश्वयोनिरयो निजः भूर्भुवः सुवरों चैव भक्ता चैव महाबलः पंचविंशतिनामानि पुण्यानि नेतात्मना नन्दगोपगृहासीना विष्णुना कीर्तितानि वै यः पठेत् प्रातरुत्थाय प्रयतः सुसमाहितः विपरीतोऽपि भगवान् प्रीतो भवति वै गुरुः यः शृणोति गुरुस्तोत्रं चिरञ्जीवेन्न संशयः बृहस्पतिकृता पीडा न कदाचित् भविष्यति इति श्री बृहस्पति पंचविंशति नाम स्तोत्रं सम्पूर्णम् ओम बृहस्पतिग्रहाय नमः ओम बृहस्पतिग्रहाय नमः श्री बृहस्पति स्तोत्रम् अस्य श्री बृहस्पति स्तोत्रस्य गृच्छमद ऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पति प्रीत्यते जपे विनियोगः गुरुर्बृहस्पतिर्देवः जीवः गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदम्बरः वागीशो दिषणो दीर्घश्मश्रुः पीताम्बरो युवा सुधा दृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकर सौम्यमूर्तिः सुराच्यः कुङ्कुमद्युतिः
लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यपितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मत्यो पापं नश्यति नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः इति स्कन्दपुराणे श्रीबृहस्पति स्तोत्रं सम्पूर्णम्। अथ बृहस्पति अष्टोत्तरशतनामस्तोत्रम् अद्य करिष्ये नमः। ॐ गुरुर्गुणवरो गोप्ता गोचरो गोपतिप्रियः गुणी गुणवतां श्रेष्ठो गुरूणां गुरुरव्ययः जेता जयन्तो जयदो जीवोऽनन्तो जयावहः अङ्गीरसोद्वरासक्तो विविक्तोद्वरकृत्परः वाचस्पतिर्वशी वश्यो वरिष्ठो वाग्विचक्षणः चित्तशुद्धिकरश्रीमान् चैत्रचित्रशिखण्डिजः बृहद्रथो बृहद्भानुर्बृहस्पतिरभीष्टदः सुराचार्यः सुराराज्यः सुरकार्यहितङ्करः गीर्वाणपोषको धन्यो गीष्पतिर्गिरिशो नगः धीवरो जिषडो दिव्यभूषणो देवपूजितः धनुर्धरो दैत्यहन्ता दयासारो दयाकरः दारिद्र्यनाशको धन्यो दक्षिणायन संभवः धनुर्मीनादिपो देवो धनुर्बाणधरो हरिः अङ्गीरसाब्जसञ्जातः अङ्गीरसकुलोद्भवः सिन्धुदेशाधिपो धीमान् स्वर्णवर्णश्चतुर्भुजः हेमाङ्गदो हेमभूषणभूषितः पुष्यनाद पुष्यरागमणिमण्डलमण्डितः काशपुष्पसमानाभः कलिदोषनिवारकः इंद्रादिदेवो देवेशो देवतावेशदायकः असमानबलः सत्त्वगुणसम्पद्विभासुरः भूसुराभीष्टदो भूरि यशः पुण्यविवर्धनः धर्मरूपो धनाध्यक्षो धनदो धर्मपालनः सर्ववेदान्ततत्त्वज्ञः सर्वापद्मे निवारकः सर्वपापप्रशमनं स्वमतानुगतामरः ऋग्वेदपारगोरुष्टराशिमार्गप्रचारकः सदानन्दः सत्यसन्धः सत्यसङ्कल्पमानसः सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः ब्रह्मपुत्रो ब्रह्मणेशो ब्रह्मविद्याविशारदः समानादिकनिर्मुक्तः सर्वलोकवशंवदः ससुरासुरगन्धर्ववन्दितः सत्यभाषणः नमः सुरेन्द्रवन्द्याय देवाचार्याय ते नमः नमस्ते अनन्तसामज्या वेदसिद्धान्तपारगः सदानन्द नमस्तेस्तु नमः पीडाहराय च नमो वाचस्पते तुभ्यं नमस्ते पीतवाससे नमो अद्वितीय रूपाय लंबकूचाय ते नमः नमः प्रवृष्टनेत्राय विप्राणां पतये नमः इति श्री बृहस्पति अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णाधिकपाठः। नमो भार्गवशिष्याय विपन्नहितकारिणे नमस्ते सुरसैन्यानां विपत्तित्राणहेतवे बृहस्पति सुराचार्यो दयावान् शुभलक्षणः लोकत्रय गुरु श्रीमान् सर्वगः सर्वतो विभुः सर्वेशः सर्वधातुष्टः सर्वदः सर्वपूजितः अक्रोधनो मुनिश्रेष्ठो नीतिकर्ता जगत्पिता विश्वात्मा विश्वकर्ता च विश्वयोनिरयोनिजः भूर्भुवो धनदाता च भर्ता जीवो महाबलः बृहस्पतिः काश्यपेयो दयावान् शुभलक्षणः अभीष्टफलदः श्रीमान् शुभग्रह नमोऽस्तु ते बृहस्पतिः सुराचार्यो देवासुरसुपूजितः
आचार्यो दानवारिश्चासुरमन्त्री पुरोहितः कालज्ञः कालऋग्वेत्ता चित्तगश्च प्रजापतिः विष्णुकृष्णः सदा सूक्ष्मः प्रतिदेवोज्ज्वलग्रहः इति श्री बृहस्पति अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। अथ श्री बृहस्पति कवचम्। अस्य श्री बृहस्पति कवच स्तोत्र मंत्रस्य ईश्वर ऋषि अनुष्टुप्यन्त बृहस्पति देवता गंबीजं श्रीं शक्तिः क्लीं कीलकं बृहस्पति पीडा प्रशमनार्थे बृहस्पति प्रसाद सिद्ध्यते जपे विनियोगः करन्यासः गाम अंगुष्ठाभ्यां नमः गें तर्जनीभ्यां नमः गों मध्यमाभ्यां नमः गैं अनामिकाभ्यां नमः गौं कनिष्ठिकाभ्यां नमः गहः करतल करपृष्ठाभ्यां नमः गन्यासः गां हृदयाय नमः ह्रीं शिरसे स्वाहा ओं शिखायै वषट् गैं कवचाय हुं गौं नेत्रत्रयाय वौषट् गहः अस्त्राय पट् ध्यानम् अभीष्टवरदं देवं सर्वज्ञं सुरपूजितम् अष्टमालाधरं शान्तं प्रणमामि बृहस्पतिम्। अध कवचः बृहस्पति शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे वे भीष्टदाभीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीश कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्या गुरुवे पातु वाक्पतिः जानुजङ्घे सुराचार्योपादौ विश्वात्मकस्तदा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् अवाप्नोति सर्वत्र विजयी भवेत् इति श्रीब्रह्मयामलोक्तं श्रीबृहस्पति कवचं सम्पूर्णम्। लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु। ओम शांति शांति शांतिः। देवानां च गुरुं च श्री गुरुभ्यो नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि